श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् एकाशीतितमः सर्गः। ततो नान्दीमुखीं रात्रिं भरतं सूतमागधाः। तुष्टवुः सविशेषज्ञा स्थवैर्मङ्गलसंस्थवैः सुवर्णकोनाभिहतः प्राणदद्या मधुन्दुभिः। धद्मुशङ्काशशतशो वाद्यांशोचावरस्थावरस्वरान् सतूर्यघोषः सुमहान् महान् दिवमापूरयन्निव भरतं शोकसन्तप्तं भूयश् शोकैररन्धयन्। ततः प्रबुद्धो भरतस्तं घोषं सन्निवर्त्य च नाहं राजेति चोक्त्वा तं शत्रुघ्नमिदमब्रवीत्। पश्य शत्रुघ्नकैकेया लोकस्यापकृतं महत्। विसृज्य मयि दुःखानि राजा दशरथो गतः। तस्यैषा धर्मराजस्य धर्मफूला महात्मनः। परिभ्रमति राजश्रीर्नैरिवाकर्णिका जले। यो हि न सुमहान्नाथः सोऽपि प्रव्राजितो वने। अनया धर्ममुत्सृज्य मात्रा मे राघव स्वयम्। इत्येवं भरतं वीक्ष्य विलपन्तम् अचेतनं कृपणारुरुदुः सर्वा सुस्वरं योषितस्तदा। तथा तस्मिन् विलपति वसिष्ठो राजधर्मवित्। सभामिक्ष्वाकुनाथस्य प्रविवेश महायशाः। शातकुम्भमयीं रम्यां मणिहेम समाकुलां सुधर्मामिव धर्मात्मा सघनः प्रत्यपद्यत। सकाञ्चनमयं पीठं स्वस्यास्तरणसंवृतम्। अद्यास्त सर्ववेदज्ञो दूताननुशशासः च। ब्राह्मणान् क्षत्रियान् योधान् अमात्यान् गणवल्लभान् क्षिप्रमानयता व्यग्राः कृत्यमात्ययिकं हिनः। स राजपुत्रं शत्रुघ्नं भरतं च यशस्विनं सुधाजितं सुमन्त्रं च ये च तत्र हिता जनाः। ततो हलहला शब्दो महान् समुदपद्यत। ततैरश्वैर्गजैश्चापि जनानामुपगच्छताम्। ततो भरतमायान्तं शतक्रतुमिवामराः। प्रत्यनन्दन् प्रकृतयो यथा दशरथं तथा। हतैव यन्तिमिनागतगसंवृतः स्तिमितज्जलो मणिशङ्ख शर्करः। दशरथसुत शोभिता सभा सदशरथेव बभूव सा पुरा। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे एकाशीतितमः सर्गः।